व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानः श्रीरमृतविशदैरिंशः पलावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। साम्प्रतं विप्रतिषेधे परं कार्यमिति सूत्रस्य उपरि व्याख्यानं प्रचलति। पूर्वदिने उमगादेशश्च इस्य एतस्य व्याख्यानं सञ्जातं यत्र उमगादेशश्चेति वक्तव्यं प्रादुद्रुवत् प्राशुश्रुवत् इति। अत्र पूर्वदिने एतस्य यद् व्याख्यानं जातं तत्र प्रादुद्रुवत् इति प्रयोगः लुङ्लकारस्य बहुवचनस्य इति कथितं मया आसीत्, तत् उचितं नासीत्। वस्तुतः इदम् एकवचनस्य रूपं वर्तते इति ध्येतव्यं सर्वैः ध्यातव्यम्। अत्र एतस्य साधुत्वप्रकारः वर्तते। द्रु इति धातुः लुङ्लकारः अडागमः, तत्र प्रथमपुरुषैकवचने तिप्प्रत्ययः प्रादृति इति भवति। इतस्य सूत्रेण इकारस्य लोपः भवति, प्रादु तो इति जायते। अत्र श्रीलिमुत्तिनेन चिलि प्रत्ययः तं प्रवाद्य अत्र तस्य स्थाने णीयशिरोदृश्यभ्यः करतरिचङ् सूत्रेण चङ् भवति। प्रादृ चङ् इत्यत्र चकारसङ्गकारस्य लोपे सति प्रादृ अ त इति स्थितिः वर्तते। अनन्तरं द्वित्वम् अभ्यासादिकार्ये कृते सति अद्रु द्रु अ त इति भवति। उमगादेशे सति प्रादुद्रुवत् इति रूपं भवति। एवं रूपेण प्राशुश्रुवत् इत्यस्यापि स्थितिः वर्तते। अत्र उमगादेशस्य प्राप्तिर्भवति, अथ च गुणस्य प्राप्तिर्भवति। अत्र किं भवेत्? अत्र प्रश्नः भवति गुणः केन भवति अत्र चेत् अत्र सार्वधातुकारधातुकयोः इति मत्वा अत्र गुणः क्रियते तन्न भवितुमर्हति किङ्चिच्चै सूत्रेण तस्य निषेधः। अपि तु अत्र गुणस्य प्राप्तिः टिप् इति प्रत्ययम् आदाय उगन्तलघुस्थस्य सूत्रेण प्राप्तिः भवति। परत्वात् गुणः अत्र प्राप्नोति। अन्तरङ्गत्वात् तत्र गुणं प्रबाध्य अत्र उमगादेशो भवति। तेन प्रादुद्रुवत् प्राशुश्रुवत् इति रूपं सिद्ध्यति इति एवम् एतस्य स्वरूपम् अस्ति। अतः एतस्मिन् विषये यतोहि प्रादुद्रुवत् इति बहुवचनस्य रूपे इति अस्माभिः कथितमासीत्, तद्विषयं जनः क्षन्तव्यः, यतोहि एतत् एकवचनस्य रूपं वर्तते। अस्तु तावत्। श्वे सम्प्रसारणपूर्वत्वं यणादेशात् इति वार्तिकस्य व्याख्यानं वर्तते। श्वी इति धातुः वर्तते, तस्मात् तत्र लेट् लकारः प्रथम पुरुष द्विवचनस्य बहुवचनस्य च रूपस्य अत्र स्थितिः वर्तते। सुषुवतुः सुषुवुः इति। अत्र किं वर्तते? तत्र श्व अतुस् इत्यवस्थायां तत्र पूर्वं द्वित्वस्य प्राप्तिर्भवति, सम्प्रसारणस्य प्राप्तिर्भवति। तत्र पूर्वं सम्प्रसारणं जायते, तेन तत्र शु अ अतुष् इति भवति। शु अ अतुष्। अ इति श्वघटकस्य न श्वी इति तत्र श्वी इति धातु वर्तते, तत्र इ इति वर्तते। शु इ अतुस् इति वर्तते। अस्याम् अवस्थायां सम्प्रसारणाच्च इति सूत्रेण अत्र तत्र पूर्वरूपस्य प्राप्तिर्भवति। एनेकाचो संयोगपूर्वस्य इति सूत्रेण यणः प्राप्तिर्भवति। अत्र किं भवेत्?
परत्वात् तत्र एणादेशस्य प्राप्तिः भवति, किन्तु अन्तरङ्गत्वात् अत्र पूर्वरूपं भवति, तेन शु अतुस् इति जायते। अनन्तरं द्वित्वादिकारे सति शु शु अतुस् इत्यवस्थायाम् अत्र उमगादेशे कृते सति शुशुवतुः इति रूपं शुशुः इति रूपं जायते। एवं एतस्य सूत्र तत्र वार्तिकस्य व्याख्यानं वर्तते। एवमेव ह्व आकार लोपात् इति वार्तिकं वर्तते। अत्र किमस्ति, ह्वे आह्वान इति धातुः वर्तते। अयं धातुः तत्र जुहोत्यादिगणस्य वर्तते। अत्रापि लिट् लकारः प्रथम पुरुषस्य द्विवचनस्य बहुवचनस्य च रूपम् अत्र दत्तं वर्तते, जुहवतुः जुहुवुः। अत्रापि तथैव। अत्र किमस्ति, ह्वे अतुस् इत्यवस्थायाम् अत्र ह्व सम्प्रसारणम् इति सूत्रेण सम्प्रसारणस्य प्राप्तिर्भवति। तत्रैव अभ्यस्तस्य च इति सूत्रमस्ति, तेन अत्र सम्प्रसारणस्य स्थितिरस्ति। अत्र सम्प्रसारणे सति तत्र ह उ ए अतुस् इत्यवस्था वर्तते। अस्याम् अवस्थायाम् अत्र आतोलोप इति च इति सूत्रेण आकारस्यापि प्राप्तिः वर्तते, अथ च पूर्वरूपस्यापि प्राप्तिर्वर्तते। सम्प्रसारणस्य इति सूत्रेण पूर्वरूपस्य प्राप्तिर्भवति। अत्र किं भवेत्, अत्र परत्वात् आकारस्य लोपस्य प्राप्तिर्भवति, किन्तु अन्तरङ्गात् अत्र पूर्वरूपं भवति। पूर्वरूपस्य अनन्तरम् अत्र उमगादेशे सति अत्र जुहुवतुः जुहुवुः इति रूपं निष्पद्यते। अत्र वस्तुतः अत्र स्थानिवद्भावात् अत्र सम्प्रसारणे कृते यदि आकारस्य लोपः स्यात् तदा स्थानिवद्भावात् असिद्धवत्राभावात् इति सूत्रेण अवम् उमगः इत्यस्यापि हानिः स्यात् इति कृत्वा अत्र परत्वात् आकारस्य लोपः प्राप्नोति, तं प्रबाद्य अन्तरङ्गत्वात् अत्र पूर्वरूपं भवति। अनन्तरम् उमगादेशः फलतः जुहुवतुः जुहुवुः इति रूपस्य स्थितिर्जायते। एवमेव अग्रे वार्तिकं वर्तते स्वरो लोपात्। स्वरो लोपात् इति विषये तावत् अत्र ज्ञातव्यं वर्तते। प्रयोजनं सौ औपगवी सौदामिनी स्वरस्य प्राप्नोति, लोपश्च परत्वात् लोपः स्यात्, स्वरो भवति अन्तरङ्गतः। अत्र एवमस्ति, उपगोरपत्यं स्त्री औपगवी, सुदाम्नः इयं सौदामिनी, एवं स्वरूपमस्ति। अत्र एवं भवति, उपगु शब्दात् अपत्यर्थे अत्र अण् प्रत्ययः, तेन औपगव इति रूपं भवति। अनन्तरम् अण्त्वात् तत्र टिड्ढाण् इति सूत्रेण ङीपि सति औपगवी इति रूपं निष्पद्यते। एवं तस्येदं सूत्रेण सुदामन शब्दात् अण् प्रत्ययादिवृद्ध्यादिकार्ये कृते सति सुदामन इति भवति। स्त्रीत्वविवक्षायां ङीपि सति अत्रापि तत्र सौदामिनी इति रूपं निष्पद्यते। अत्र एवं भवति, औपगव इ सौदामन इ इत्यवस्था वर्तते। अत्र यः अण् प्रत्ययः तदर्थम् अत्र तत्र प्रत्ययाद्युदात्तः इति सूत्रेण अत्र प्रत्ययस्य आद्युदात्तता प्राप्नोति। औपगव इत्यत्रापि सौदामन इत्यत्रापि। अथ च भवसंज्ञायां जातायां यस्येत्य सूत्रेण अकारस्य लोपस्यापि प्राप्तिः भवति। अत्र किं भवेत्, पूर्वं स्वरः स्यात्, अकार लोपो वा स्यात्। अस्याम् अवस्थायाम् अत्र परत्वात् लोपस्य प्राप्तिः भवति, किन्तु अन्तरङ्गत्वात् पूर्वं स्वरः भवति, स्वरस्य अनन्तरम् अत्र लोपः भवति। तेन किं जायते, अत्र भवति एवं, यदा
तत्र उदात्त स्वरस्य अनन्तरम् अत्र पुनः अकारस्य तस्य उदात्तस्य लोपः भवति। लोपस्य अनन्तरम् अत्र ङीप् यतोहि पित् वर्तते, अनुदात्तौ सुप्पितौ इति सूत्रेण ङीप् घटकः यः ईकारः वर्तते अत्र सौदामिनी औपगवि इत्यत्र, सः ईकारः तत्र अनुदात्तः भवति। किन्तु अत्र एकं सूत्रं वर्तते, अनुदात्तस्य च यत्रोदात्तलोपः इति सूत्रमस्ति। अनेन सूत्रेण एतस्य तात्पर्यं वर्तते, यस्मिन् अनुदात्ते परे उदात्तः लुप्यते तस्य उदात्तः स्यात्। फलतः अत्र उदात्तस्य अत्र औपगव इत्यत्र वा घटकः यः अकारः अणुरूपः, एवं सौदामनि तत् नकार घटकः यः अकारः अणुरूपः, सः उदात्तः पूर्वं विहितः। तस्य उदात्तस्य अकारस्य लोपः भवति तत्र निमित्ते इ इति परे, यतोहि यस्येति च इति सूत्रं वर्तते। भसङ्कस्य अवर्ण अकारस्य इकारस्य लोपः भवति, ईकारे तद्धिते च परे, अत्र ईकारे परे वर्तते तस्य लोपः भवति। स च ईकारः अनुदात्तः वर्तते, तो तस्मिन् परे अत्र अकारस्य लोपः, फलतः सः अनुदात्तः ईकारः उदात्तः भवति, अनुदात्तस्य यत्रोदात्तलोपः इति सूत्रेण। चेत् पूर्वं तत्र अकारस्य लोपः स्यात्, तर्हि तस्याम् अवस्थायाम् अत्र किं भवेत्? अत्र किं स्यात्? यतोहि अत्र यदा स्वरस्य प्राप्तिरेव न स्यात् तर्हि सः प्रत्यय, यद्यपि प्रत्ययः अनुदात्तः भवति इति रीत्या सः उदात्तः भवति, किन्तु शास्त्रे सूत्रेणैव कार्यं भवति इति कृत्वा सूत्रस्य प्रवृत्तेः प्रागेव तस्य लोपः क्रियते, तर्हि तत्र न कश्चन स्वरः स्यात् इति वक्तुं शक्यते। फलतः तत्र तस्य लोपे सति ङीम् घटकः यः ईकारः सः अनुदात्तः एव सदैव स्यात्, तत्र उदात्तता न भवेत्। यदा पूर्वं स्वरः क्रियते अनन्तरं तस्य लोपः क्रियते तर्हि अत्र उदात्तनिवृत्तिस्वरः अर्थात् तत्र यः अनुदात्तः ङीप् इत्यस्य यः ईकारः वर्तते औपगवी सौदामिनी इत्यत्र, सः अनुदात्तस्य यत्रोदात्तलोपः इति सूत्रेण उदात्तः भवति इति लाभः वर्तते इति तात्पर्यं वर्तते। अनया रीत्या एतस्य सूत्रस्य प्रयोजनं सिद्ध्यते। अग्रे अस्ति प्रत्ययविधिरेकादेशात्। अत्र अत्रापि प्रत्ययविधि रेकादेशात् किं तात्पर्यं वर्तते? प्रत्ययविधिः एकादेशात् भवति अन्तरङ्गतः प्रयोजनम् अग्निरिन्द्रः वायुरुदकं प्रत्ययविधिश्च प्राप्नोति एकादेशस्य प्रत्वात् एकादेशः स्यात् प्रत्ययविधिर्भवति अन्तरङ्गतः। अत्रापि वाक्यसंस्कारपक्षः एव, अतएव एते प्रयोगाः ये दत्ताः सन्ति तर्हि वाक्यस्य विभज्यान्वाख्यानपक्षे अर्थात तत्र वाक्यसंस्कारपक्षे इत्यर्थः। यद्यपि एवमस्ति तत् अविभक्तिं न प्रयुञ्जीत इति रीत्या पूर्वं तस्मात् शब्दात् विभक्ति स्यात्, विभक्त्योत्पत्त्यनन्तरं तत्र सवर्णस्य परत्वाभावात् अत्र सवर्णदीर्घस्य प्राप्तिरेव नास्ति। फलतः एतद् उदाहरणं कथमपि सम्भवति इति वक्तुं शक्यते। तथापि वाक्यस्य विभज्यान्याख्याने अर्थात् वाक्यसंस्कारपक्षे यदा अग्नि इन्द्र इति वर्तते, अग्नि इन्द्र
इति अग्नि इति प्रकृति इंद्र इति प्रकृति अस्याम अवस्थायां प्रत्ययस्य प्राप्ति सन्निहिता वर्तते अग्निशब्दादपि इंद्रशब्दादपि अथ च सवर्णदीर्घस्यापि स्थितिः वर्तते पूर्वमुख्या स्यात् अस्याम अवस्थायाम् एतत् वर्तते अत्र परत्वात् यद्यपि अत्र एकादेशस्य अर्थात् सवर्णदीर्घस्य प्राप्तिर्वर्तते किन्तु प्रत्यय विधिर्भवति अंतरंगतः यतोहि यः एकादेशः सः अग्नि घटकस्य इकारस्य इंद्र घटकस्य इकारस्य च अपेक्षां विदधाति प्रत्ययश्च केवल अग्निपदमेव वाञ्छति इति कृत्वा अंतरंगत्वात् अथ च अंतर्भूतनिमित्तकत्वात् अग्निशब्दात् पूर्वं प्रत्ययः अनन्तरं तत् भिन्नं कार्यं भवति यदा प्रत्ययः भवति तदा तस्य तत्र अनुबन्धलोपे रुत्वे उकारस्य लोपे अग्नि र इंद्र र अग्नि घटकात् रकारात् परः तत्र इंद्र घटकः इकारः वर्तते तत्र वर्णसम्मेलनं भविष्यति तत्र इंद्र शब्दात् भीतः यः सकारः तस्य रुत्वे उकारस्य लोपे रेफस्य अवसानसंज्ञां जातायां विसर्गे कृते सति अग्निरिन्द्रः इति भवति एवं वायुरुदकम् इत्यत्रापि तथैव बोध्यम् अत्रापि वायु उदक इति वर्तते तत्र प्रत्ययस्य प्राप्तिर्वर्तते एवं तत्र सवर्णदीर्घस्य प्राप्तिः वर्तते अत्रापि परत्वात् एकादेशस्य प्राप्तिर्भवति तं प्रबाध्य अत्र प्रत्ययविधि भवति अर्थात् तत्र सुप्रत्ययः भवति तत्रापि रुत्वे सकारस्य रुत्वे उकारस्य लोपे वायुर उदकं वर्णसम्मेलने वायुरुदक उदक शब्दादपि सुप्रत्ययः उदक शब्दस्य नपुंसकत्वात् तस्य स्थाने अमादेशः उदक पूर्वरूपे कृते सति वायुरुदकम् इति निष्पद्यते एवम् अत्रापि तादृशः एव विचारः वर्तते यस्य विषये विचारः सञ्जातः अन्यत् प्रयोजनं प्रदर्शयति कात्यायनः यणादेशाच्च इति प्रयोजनं वर्तते अत्रापि तथैव स्थितिः अस्ति यथा अग्निरिन्द्रः वायुरुदकम् इत्यत्र तथैव अत्रापि अग्निरत्र वायुरत्र अत्रापि वाक्यसंस्कारपक्षः अग्नि अग्नि अत्र इति वर्तते अत्र इति अव्ययपदम् अथवा इदं शब्दात् तत्र त्रल प्रत्ययः अस्मिन् इति यत्र इदं घटकस्य तत्र इदमः तत्र इदं घटकस्य अत्र अद्य तदानीनमः इति सूत्रेण अत्र अत्वे पररूपे च कृते सति अत्र ईद इति भवति अत्र हलादि प्रत्यय परे अत्र इद भागस्य लोपे अत्र किं भवति अत्र इति भवति अत्र जायते अग्निरित्यत्रापि अग्निशब्दात् तत्र सुप्रत्ययस्य प्राप्तिर्भवति अथ च अग्नि अत्र इत्यवस्थायाम् अत्र यणः अपि प्राप्तिर्भवति परत्वात् यणः प्राप्तिः भवति किन्तु अन्तरङ्गत्वात् अत्र सुविभक्तिरुत्पद्यते फलतः तस्य स्थाने रुत्वे उकारस्य लोपे वर्णसम्मेलने अग्निरत्र वायुरत्र इति सिद्ध्यति अत्रापि तथैव टिप्पणीकारः अत्रापि कथयति यतोहि केवलं भाष्यग्रन्थः यणादेशाच्चेति वक्तव्य अग्निरत्र वायुरत्र एतावानेव ग्रन्थः वर्तते किन्तु यथा सर्वत्र परत्वात् एकादेशः स्यात् प्रत्ययर्भवति अन्तरङ्गतः इत्यपि अंशः अत्र अपेक्षते स च पूरणीयः सः अंशः तस्मादेव टिप्पणीकारः प्रत्ययविधिश्च प्राप्नोति यणादेशश्च परत्वात् यणादेशः स्यात् प्रत्ययर्भवति अन्तरङ्गतः इत्यंशः भाष्यस्य अत्रापि देयः इति टिप्पणीकारः अत्र प्रतिपादयति दादिमतः एवमेव लादेशे वर्णविधेः इति वार्तिकमस्ति लादेशो वर्णविधेः भवति अन्तरङ्गतः प्रयोजनं पठतु अत्र पठत्वत्र पचत्वत्र पठत्वत्र अत्र किमस्ति अत्र एवमस्ति पच धातुः अत्रापि वाक्यसंस्कारपक्षः पच धातुः अत्र इति अव्ययपदं तद्धितान्तम्
तत्र पच धातोः अत्र लोट् लकारस्य प्राप्तिरस्ति। अथ च अत्र लोट् लकारे सति तत्स्थाने प्रथम पुरुषैकवचने तिप् प्रत्ययः पच तत्र पच ति पठ ति इत्यवस्थायां सार्वधातुकसंज्ञायां जातायाम् अत्र शपि अनुबन्धलोपे पच आति पठ आति वर्णसम्मेलने पचति पठति इति भवति। अत्र एरुः इति सूत्रेण अत्र ति घटकस्य इकारस्य स्थाने उकारस्य आदेशस्य प्राप्तिः अथ च यणः प्राप्तिः। फलतः अत्र परत्वात् यणादेशः प्राप्नोति, लादेशो भवति अन्तरङ्गतः। अत्र प्रश्नः भवति लादेशस्तु ति इति भवति। ला इत्यवस्थायां यणः प्राप्तिर्नास्ति। लादेशे तु तत्र ति इत्यस्य संजाते सति लादेशः प्राप्नोति यणादेशस्य इति कथनं भाष्यकारस्य कथं संगतं स्यात् इति प्रश्नः। अत्र कथम् एतस्य स्वरूपं वक्तुं शक्यते। अत्र लादेश इति शब्दस्य वर्तते। लादेशः शब्दः लादेशस्थानिकः आदेशः इति लादेशः। लादेशस्थानिकः आदेशः इति लादेशः। लादेशः भवति इति तत्स्थानिकादेशः उ इति। अतः लादेश शब्दः लादेशस्थानिक आदेशपरकः वर्तते। अर्थात् लादेश इति शब्दस्य लास्थानिका आदेशे अर्थे तत्र लक्षणः भवति। तेन लादेश इति पदेन लादेशस्थानिकः उकारः आदेशः अत्र गृह्यते इति एतस्य तात्पर्यं भवति। इत्थम् अत्र लादेशो भवति अन्तरङ्गतः इति निष्पद्यते। अर्थात् लादेशः लादेशस्थानिकः आदेशः अत्र ति घटकस्य इकारस्य स्थाने उकारः भवति। तेन पचतु अत्र पठतु अत्र इति सिद्ध्यति। अनन्तरं यणिसते पचत्वत्र पठत्वत्र इति जायते इति अपरं प्रयोजनं भगवता कात्यायनेन भाष्यकारेण च व्याख्यातं वर्तते। अन्यत् प्रयोजनं वर्तते तत्पुरुषान्तोदात्तत्वं पूर्वपद प्रकृतिस्वरात् इति वार्तिकम्। अर्थात् तत्पुरुषान्तोदात्तत्वं पूर्वपद प्रकृतिस्वरात् भवति। किं तात्पर्यम् एतस्य? तत्र यत्र स्वर विधानं समास विषये भवति तत्र समास स्वर विषये तत्र एवं स्थितिः अस्ति। किमस्ति स्थितिः? यत्र पूर्वं सूत्रं वर्तते यः समासस्य अन्तस्य उदात्तत्वं ददाति, तत्र सूत्रं वर्तते समासस्य अन्तः उदात्तः भवति तस्य तात्पर्यम्। तो येऽपि समस्तशब्दाः ते सर्वेपि अनेन सूत्रेण पूर्वं तत्र अन्तोदात्ताः भवन्ति इति एतत् सूत्रस्य प्रयोजनं वर्तते। किन्तु तस्य अपवादसूत्रं वर्तते बहुव्रीहो प्रकृत्या पूर्वपदम्। बहुव्रीहि समासे पूर्वपदस्य प्रकृतेः यः स्वरः सः भवति तस्य यथा तत्र उदाहरणत्वेन पूर्वं दीयते। यथा अत्र प्रयोगः भवति तत्र यथा तत्र आकाशात् पतितः आकाशपतितः आकाशं पतितः इति आकाशपतितः इति। अत्र आकाशपतित शब्दात् अत्र कः स्वरः स्यात्? यतोहि आकाशस्य तत्र भिन्नः स्वरः, पतित इत्यस्य भिन्नः स्वरः। किन्तु यदा समासः भवति तदा समासस्य सूत्रेण अन्तः तत्र पतित घटकः तकार घटकः हकारः स उदात्तः भवति।
यह अत्र उदात्तः तम एकं विहाय अनुदात्तं पदमेकवर्जम् इति सूत्रेण अन्ये अज्वर्णाः उदात्ताः भवन्ति इति तत्स्वरूपं वर्तते। किन्तु बहुव्रीहौ प्रकृत्या पूर्वपदम् इति सूत्रं यत्र बहुव्रीहिः भवति, तो बहुव्रीहौ तत्र पूर्वपदस्य यः मुख्यः स्वरः स एव समस्तस्य स्वरः भवति इति पूर्वपदस्वरस्य तत्र स्वरूपम्। अत्र तस्मिन् विषये विचारः वर्तते। तत्पुरुषान्तो दात्तत्वं पूर्वपदप्रकृतिस्वरात्, तत्पुरुषान्तो दात्तत्वं पूर्वपदप्रकृतिस्वरात् भवति अन्तरङ्गतः इति। तत्र तत्पुरुषान्तो दात्तत्वं प्राप्नोति, पूर्वपदप्रकृतिस्वरत्वं भवति, किन्तु पूर्वपदप्रकृतिस्वरात् भवति अन्तरङ्गतः तत्पुरुषो दात्तत्वं। प्रयोजनं किं वर्तते? पूर्वशाला प्रियः इति रूपेण। तो पूर्वाचाशो शाला इति पूर्वशाला, पूर्वशाला प्रिया यस्य स पूर्वशाला प्रियः इति एतस्य रूपं वर्तते। अत्र पूर्वशाला इति शब्दः अत्र किमस्ति? अत्र तत्पुरुष समासः। अत्र तत्पुरुष समासस्य सत्वात् समासस्य इति सूत्रेण अन्तोदात्तस्य प्राप्तिः भवति, किन्तु पूर्वशाला प्रियः इत्यत्र बहुव्रीहि समासो वर्तते, तेन पूर्वपदप्रकृतिस्वरस्य प्राप्तिर्भवति। अत्र किं भवेत्? पूर्वशाला प्रियः अपरशाला प्रियः इत्यत्र अत्र उच्यते तत्पुरुषान्तो दात्तत्वं प्राप्नोति पूर्वप्रकृतिस्वरत्वं च परत्वात् पूर्वप्रकृतिस्वरत्वं स्यात्। यो हि परं तद्वर्तते। यो समासस्य इति सूत्रं तत्र षष्ठाध्यायस्य प्रथमपादस्य 23+200तमं सूत्रं वर्तते। एवं बहुव्रीहौ प्रकृत्या पूर्वपदम् इति यत् सूत्रं तत् षष्ठाध्यायस्य द्वितीयपादस्य प्रथमं सूत्रं वर्तते। अतः पश्चात् वर्तते तत् सूत्रं। परत्वात् अनेन सूत्रेण अत्र पूर्वपदस्वरस्य स्थितिर्भवति। किन्तु अत्र भाष्यकारः कथयति तत्पुरुषोदान्तत्वं भवति अन्तरङ्गतः। अत्र समासस्य इति सूत्रेण तत्पुरुषोदान्तत्वं भवति पूर्वम्, अनन्तरं तत्र तस्य स्थितिः वर्तते। अत्र भाष्यकारः कथयति पूर्वाशाला प्रिया अस्य, नत्र प्रदीपकारः व्याख्याति तस्य विषये। पूर्वाशाला प्रिया अस्य इति त्रिपद बहुव्रीहि। अत्र पूर्वाशाला इत्यत्र तहि धातोर्थपदसमाहारे च इति सूत्रेण पूर्वशाला इत्यत्र तत्पुरुष समासः। अनन्तरं तत्र त्रिपद बहुव्रीहि निमित्तः अत्र पूर्वपदप्रकृतिस्वरस्य प्राप्तिर्भवति। तत्र बहिरङ्गत्वात् अत्र न प्रवर्तते। तेन तत्पुरुषाश्रयं शाला शब्दान्तस्य उदात्तत्वं भवति। अत्र पूर्वशब्दः स्वाङ्गसिटा मदन्तानाम् इति सूत्रेण आद्युदात्तः वर्तते। अतः अत्र अन्तोदात्तता भवति। एवं एतस्य स्वरूपं वर्तते। इत्थं बहूनि प्रयोजनानि एतस्य सूत्रस्य अत्र प्रदर्शितानि। तत्र प्रयोजनं यणेकादेशोत्तोत्वानि गुणवृद्धिनिर्वचनाल्लोपस्वरेभ्यः प्रथमं प्रयोजनं। द्वितीयं प्रयोजनं वर्तते अत्र इणङीषीणा माद्गुणः सवर्णदीर्घत्वात्। तृतीयं प्रयोजनं वर्तते ऊङ्गापोरेकादेश इत्तुलोपाभ्यां। चतुर्थं वर्तते आत्मनपुंसकोपसर्जनह्रस्वत्वान्ययवायावेकादेशात् तुग्विधिभ्यः। चतुर्थं प्रयोजनं वर्तते
तु यणैकादेश गुणवृद्ध्यौ त्वदीर्घे त्वसुमुमे त्वरिविधिभ्यः पंचमम् अनगाङ्भ्यां षष्ठम् इयङादेशो गुणात् सप्तमम् ओगादेशश्च अष्टमं श्वे संपूर्ण संप्रसारण पूर्वत्वं यणादेशात् अत्र अष्टमं ह्व आकार लोपात् नवमं स्वरो लोपात् दशमं प्रयोजनं प्रत्यय विधिरेकादेशात् एवं एकादशं प्रयोजनं यणादेशात् अनन्तरं लादेशो वर्णविधे अनन्तपुरुषान्तो दात्वं पूर्वत्प्रतिसुरात् एतानि प्रयोजनानि विप्रतिषेधे परम कार्यमिति सूत्रस्य प्रदर्शितानि भगवता कात्यायनेन तानि च प्रयोजनानि व्याख्यातानि भगवता पतञ्जलिना। अधुना भाष्यकारः प्रतिपादयति एतानि एतस्याः परिभाषायाः प्रयोजनानि। विप्रतिषेधे परम कार्यम् इति सूत्रं परिभाषासूत्रं वर्तते। अतः भाष्यकारः कथयति एतानि एतस्याः परिभाषायाः प्रयोजनानि सन्ति। यदर्थम् एषा परिभाषा कर्तव्या, यदर्थम् अर्थात् तेषां प्रयोजनानां सिद्धये एषा विप्रतिषेधे परम कार्यम् इत्येषा परिभाषा कर्तव्या, स्वीकरणीया। यदि सन्ति प्रयोजनानि एषा क्रियते, अर्थात् यदि सन्ति प्रयोजनानि प्रयोजनानां सिद्धिरपि कर्तव्यम् अस्माद् हेतुः एषा परिभाषा क्रियते, स्वीक्रियते इत्यर्थः। ननु चेयं च कर्तव्या। अधुना उच्यते एका अपरापि काचन परिभाषा वर्तते, सापि स्वीकरणीया भवति। यतोहि अत्र अन्तरङ्गत्वात् कार्याणि कृतानि सन्ति बहूनि, तर्हि असिद्धं बहिरङ्गमन्तरङ्गे इत्येषापि परिभाषा अत्र करणीया भवति। प्रश्नः भवति किं प्रयोजनम् असिद्धं बहिरङ्गमन्तरङ्गलक्षणे इत्यस्याः परिभाषायाः? उच्यते पचावेदं पचामेदम्। किमत्र स्वरूपं भवति? अत्र पचाव इदं पचाम इदं, पचानि पचाव पचाम इति रूपं भवति। लोट्लकारस्य उत्तमपुरुषस्य द्विवचनस्य रूपं पचाव इति, बहुवचनस्य रूपं पचामो इति, अत्र इदम् इति वर्तते। पचाव इदं पचाम इदम्। अत्र एवं भवति गुणे कृते सति पचावेदं पचामेदम् इति भवति। अत्र बहिरंग लक्षणस्य गुणस्य, अत्र गुणः बहिरंगः, अत्र एत ऐ इति सूत्रेण ऐ विधायकं यत् सूत्रं वर्तते तत् अन्तरंगं वर्तते। अतः बहिरंगलक्षणस्य गुणस्य प्राप्त्यनन्तरम् अत्र किं स्यात् चेत् सिद्धं बहिरङ्गमन्तरङ्गे परिभाषा न स्वीक्रियते, तर्हि पचावेदं पचामेदम् इत्यवस्थायाम् अत्र एत ऐ इति सूत्रेण ऐ कृते सति पचावैदं पचामैदम् इति रूपं स्यात्। तच्चनिष्ठं रूपं वर्तते। तेन एषा परिभाषा क्रियते सिद्धं बहिरङ्गमन्तरङ्गलक्षणे। अन्तरङ्गे कार्ये कर्तव्ये बहिरङ्गं सिद्धं भवति। अंतरंग कार्य भवति एत इति यै विधान कार्यं, बहिरंगं भवति गुणप्रयोजनं। यदा ऐत्व कार्यम् अत्र प्रवर्तते तदा बहिरंगस्य गुणस्य असिद्धत्वात् अत्र एव एकारः एव न दृश्यते। तत्र पचाव इदं पचाम इदम् इत्येव रूपं पश्यति एत ऐ इति सूत्रं। फलतः अत्र एकारस्य ऐकारः न भवति एत ऐ इति सूत्रेण, एतत् फलं भवति एतस्य। अधुना यदा एतादृशं प्रतिपादनं जातं भगवता भाष्यकारेण, तदा भाष्यकारः अत्र प्रश्नं विदधाति। एवं तर्हि उभे तर्हि कर्तव्ये, अर्थात् विप्रषेधे परम कार्यम् इति परिभाषा भवतु। यतोहि तुल्यबल विरोधे परस्य कार्यस्य विधानाय तथा बोधनाय एषा परिभाषा विप्रषेधे परम कार्यम् इति आवश्यकी वर्तते। किन्तु यत्र परत्वादपि अंतरंगः बलीयान् भवति, तदा अंतरंगः कार्यस्य विधानाय बहिरंगस्य च असिद्धये असिद्धं बहिरंगमन्तरंगलक्षणे एषा परिभाषा कर्तव्या भवति।
फलतः उभे तर्हि कर्तव्ये, उभे परिभाषे कर्तव्ये इति प्रश्नः। भाष्यकारः प्रेरणेत्याह न भवतुमर्हति अनयैव सिद्धम्, अर्थात अनयैव परिभाषा सर्वसिद्धं भवति। इहापि स्योनः स्योना अत्रापि अत्र शिवधातुः इति वर्तते। शिवधातुः तस्मात् अत्र शिवधातोः अत्र किं भवति, अत्र क्ताप्रत्ययः तस्य न इति कृते सति सि उ न इति भवति। अत्र शिव इति वकारस्य अत्र ऊठे शिव घटकस्य उकारस्य ऊठे यणि कृते सति तत्र यणि कृते तत्र शिव इति भवति, गुणे च कृते सति स्योन इति भवति। अत्र कथयति अनयैव सिद्धे, अर्थात् स्योना स्योना इत्यत्र असिद्धत्वात् बहिरंगलक्षणस्य गुणस्य अंतरलक्षणो यणादेशः स्यात्, अर्थात् तत्र पूर्वं गुणस्य प्राप्तिर्भवति यणस्य च प्राप्तिर्भवति। अत्र बहिरंगलक्षणस्य गुणस्य अंतरंगलक्षणः यणादेशो भविष्यति। अत्र पूर्वं किं स्यात्, पूर्वं यणादेशः स्यात् अनन्तरं गुणः स्यात्, तो तदर्थम् अत्र आवश्यकं वर्तते। अनयैव अर्थात इयं या परिभाषा वर्तते सिद्धं बहिरंगम अंतरंगलक्षणे अनैव सर्वत्र कार्यं भविष्यति। विप्रस्यते परं कार्यम् इति तत्र परिभाषायाः आवश्यकता नास्ति इति वदति। कैयटः एतस्य व्याख्यानं विदधाति। इयं हि व्यापिका पूर्वोक्त प्रयोजन निष्पादनात्, पूर्वोक्त प्रयोजन निष्पादनात् इयं तत्र आवश्यकी वर्तते। शास्त्रा सिद्धात्वाश्रयणात् बहिरंग लक्षणं न तावत् प्रवर्तते। शास्त्रा सिद्धत्व पक्ष, तो शास्त्रा सिद्धत्व पक्षे यत्र शास्त्रस्य सिद्धि भवति तर्हि शास्त्रस्य अप्रवृत्तिरेव तत्र कथ्यते। शास्त्रस्य असिद्धिर्नास्ति, शास्त्रं तत्र प्रवर्त्य पुनः असिद्धं न भवति। वस्तुतः तत्र तस्य अप्राप्तिरेव कल्प्यते इति बहुत्र नागेशभट्टेनापि तथा प्रतिपादितं। तत्र यत्र तस्य सूत्रस्य तेन सूत्रेण कार्यं न भवति तस्य सूत्रस्य तत्र प्राप्तिरेव न भवति इति कल्प्यते। यतोहि किं भवति, यानि यानि तत्र उदाहरणानि भवन्ति, प्रत्येकम् उदाहरणस्य कृते तस्य शास्त्रस्य तत्र कल्पना भवति। यथा एकम एव इकोणि सूत्रं सिद्ध्युपास्यः मध्वरि धात्रंशः लाकृति इति सर्वत्र न प्रवर्तते। एवं भवति। यतोहि यदा इको एणच् इति सूत्रं प्रवर्तते तदा तस्य ऊहा क्रियते पूर्वं सिद्ध्युपास्य इत्यत्र प्रवर्तनाय, अनन्तरं पुनः कल्पना क्रियते तत्र मध्वरि इत्यस्य प्रवर्तनाय, एवं धात्रंश इत्यत्र प्रवर्तनाय, लाकृति इत्यत्र प्रवर्तनाय। यद्यपि मम कथनमिदं तत्र शोभनं न प्रतीयते, एकमेव सूत्रं श्रमं करोति, सूत्रं तु एकमेव वर्तते, तस्य तत्तत् प्रयोगस्य तस्य तत्र तस्य प्रतिकृतेः परिकल्पनं भवति। कथं प्रत्युच्चारणे सूत्रो भिद्यते, प्रत्युच्चारणे शब्दो भिद्यते इति रीत्या अत्र अतः अत्र सूत्ररूपस्य शब्दस्यापि प्रत्येकम् उच्चारणे भेदात् तद् भिन्नं भवति। तत्र व्यक्तिपक्षे, जातिपक्षे तु एकमेव सर्वं कार्यं करोति, तज्जातित्वावच्छिन्न यद् वर्तते, यानि यानि तानि तानि उच्चरितानि भवन्ति पदानि या तत् वाक्यानि युकोणि इत्यादीनि तत्सर्वत्र तादृशानुपूर्विमत्वरूपः यः धर्मः तत्सः सर्वेषु तत्र वाक्यविशेषेषु एक एव विद्यते इति कृत्वा तत्र जातिपक्षेण तत्र एकत्वं वक्तुं शक्यते, किन्तु व्यक्तिपक्षेण तत्र सर्वेषां तत्र उत्पौलं भवति, अनन्तरं तत्र तेन कार्यं भवति इति सिद्धान्तः वैयाकरणेषु विद्यते। अस्तु तावत्। अत्रापि तथैव उच्यते अनयैव सिद्धम् इहापि स्योनः
स्योना इत्यत्र सिद्धत्वात् बहिरङ्गलक्षणस्य गुणस्य अन्तर्लक्षणीयणादेशो भविष्यति एवं तत्र प्रतिपादितं वर्तते। अग्रे तत्र विचारः भवति असिद्ध यदि असिद्धं बहिरङ्गलक्षणमन्तरङ्गलक्षणे इत्युच्यते, अर्थात सिद्धं बहिरङ्गलक्षणमन्तरङ्गलक्षणे इति परिभाषा उच्यते तर्हि अक्षद्युः हिरण्यद्युः अत्र असिद्धत्वात् बहिरङ्गलक्षणस्य ऊठोऽन्तरङ्गलक्षणः यणादेशः न प्राप्नोति। अत्र अक्षैः दीव्यति हिरण्यैः दीव्यति इति प्रयोगः। अत्र अक्ष पूर्वक दीवधातोः हिरण्यपूर्वक दीवधातोः अत्र कर्मोपदात् तस्मात् धातोः अत्र किप् प्रत्ययः भवति। तस्सर्वापहारलोभे अक्षदीव हिरण्यदीव अत्र कर्मण्यणि सूत्रेण अत्र समासः उपपदमति सूत्रेण समासः अक्षदीव अक्ष हिरण्यदीव इत्यवस्थायाम् अत्र सुप्रत्ययः अत्र ऊठ संप्रसारणः भवति वकारस्य स्थाने, तेन अक्षदि उ इति भवति हरण्य दि उ इति भवति। अत्र किं जायते यणादेशोऽपि प्राप्नोति। असिद्धत्वात् बहिरङ्गलक्षण ऊठः अन्तरङ्गलक्षणः यणादेशः न प्राप्नोति। अत्र बहिरङ्गलक्षण असिद्धत्वात् बहिरङ्गलक्षणस्य ऊठः यदा अत्र अक्ष दि उ इति भवति अथवा हिरण्य दि उ इति भवति इत्यास्याम् अवस्थायाम् अत्र यणः यदा प्राप्तिर्भवति तर्हि यण भवति अन्तरङ्गः ऊठ भवति बहिरङ्गः। फलतः अत्र यण कार्य कर्तव्ये बहिरङ्गस्य ऊठः असिद्धत्वात् अत्र अक्षद्युः हिरण्यद्युः इति प्रयोगः सिद्धिर् न भवितुमर्हेत्। तस्माद् हेतोः यदा एषा परिभाषा स्वीक्रियते तर्हि अक्षद्युः हिरण्यद्युः इत्यत्र दोषः भवति इति आक्षेपः प्रदर्श्यते भगवता भाष्यकारेण। तैरेव एतस्य उत्तरमपि दीयते। असिद्धं बहिरङ्गलक्षणमन्तरङ्गलक्षणे इत्युक्त्वा ततो वक्ष्यामि नाजानन्तर्ये बहिष्टप्रकृतिः। नाजानन्तर्ये बहिष्टप्रकृतिः एषा या परिभाषा वर्तते सा अत्र प्रवर्तते। तेन अचोः आन्तर्यमाश्रित्य यत्र कार्यं विधीयते तत्र असिद्धं बहिरङ्गमन्तरङ्गलक्षणे इति परिभाषा न प्रवर्तते। अततो अचोः आन्तर्यम् आदाय कार्यं वर्तते। यतो हि अचः स्थाने इकारस्य इकः स्थाने यण् भवति अचि परे तर्हि अचोः आन्तर्यं विधाय यत्र कार्यं क्रियते। अतः नाजानन्तर्ये बहिष्टप्रकृतिः इत्यस्य प्राप्तिः अक्षद्युः हिरण्यद्युः इति विषये न स्यात्। फलतः अत्र यण् स्यात् तेन अक्षद्युः हिरण्यद्युः इत्यस्य प्रयोगस्य सिद्धिः स्यात्। अत्र दोषः न भवति। अत्र प्रश्नः भवति एतस्मिन् विषये। सा तर्हि एषा परिभाषा कर्तव्या, अर्थात् अत्र एतस्य कार्यस्य सिद्धयेऽपि एषा या परिभाषा वर्तते सा स्वीकरणीया वा उच्यते न कर्तव्या। आचार्यप्रवृत्तिर्ज्ञायते भवति एषा परिभाषा इति यदं षत्वतकोरसिद्धः इत्याह। तो षत्वतुकोरसिद्धः इति यस्सूत्रं वर्तते, यस्सूत्रं कथितं वर्तते पाणिनिना, तेन आचार्यस्य पाणिनेः प्रवृत्तिर्ज्ञापयति भवति एषा परिभाषा। अर्थात् एषा तत्र परिभाषा या वर्तते सा परिभाषा अत्र भवति, करणीया भवति। एतस्य कथमत्र भवति तथा षत्वतुकोरसिद्धः इत्यस्य विषये अत्र कैयटः अत्र प्रतिपाद्यते। कोऽसिचित् अधीत्य इति बहिरङ्गस्य एकादेशस्य असिद्धत्वात् षत्वं न भविष्यति तु प्रवर्तिष्यते इति किम असिद्धवचनेन।
अर्थात कः असिचत एवं तत्र स्वरूपं वर्तते। अच्छा अधिपूर्वक इंग धातो अत्र क्त्वा प्रत्ययः सति समासे अत्र ह्रस्व स्मृति तुकी सति अनन्तरम एकादेशे कृते सति अधीति रूपं निष्पद्यते। अत्र क असिचत इति वर्तते या क स असिचत इति वर्तते सकारस्य रुत्वे उत्वे गुणे इंगा पदान्त पूर्वरूपे कृते सति को सिचत इति रूपं निष्पद्यते। अत्र बहिरंगस्य एकादेशस्य असिद्धत्वात् अत्र बहिरंगस्य एकादेशस्य पूर्वरूपस्य एकादेशस्य असिद्धत्वात् को सिचत अत्र सिचा घटकस्य सकारस्य षत्वं न भवति। को घटकात् कोकारात् इण् रूपात् परः यः सकारः तस्य षत्वं भवति। एवमेव अत्र तस्य असिद्धत्वात् अधीत्यत्र यः एकादेशः तस्य असिद्धत्वात् ह्रस्वस्य पिति तुक इति सूत्रेण अधीत्यत्र अधि इ अत्र अधि इ य इत्यवस्थायाम् अत्र ह्रस्व तुकि सति अधि इत्य इति भवति। अनन्तरं तत्र दीर्घे कृते तत्र अधीत्य इति भवति। वस्तुतः अधि इ अथवा तत्र अधीत्वा इति भवति। अत्र किं नाम तत्र अत्र त्वा प्रत्यय कृते सति अधि इ त्वा इत्यत्र पूर्वं दीर्घः यद्यपि भवति किन्तु तस्य बहिरंगत्वात् तुक दृष्ट्या असिद्धत्वं भवति। तुक अन्तरंगं वर्तते, गुणः बहिरंगः वर्तते, तो बहिरंगस्य गुणस्य दीर्घस्य असिद्धत्वात् अत्र तुक सति अधीति रूपं निष्पद्यते। एवं विचारः अत्र सम्पन्नः भवति। एतस्मिन् विषये नागेशभट्टः सम्यक्तया प्रतिपादयति। तुक्तु प्रवर्तिष्यते इति यः ग्रन्थः वर्तते नागेश कैयटस्य तस्मिन् विषये प्रतिपादयति। समासोत्तरं ल्यप्रवृत्त्या पूर्वं पूर्वपदसम्बन्धेन समासे जाते तत्र संहितायाः नित्यत्वात् एकादेशे ल्यपि तुगपेक्षया पदद्वय संबंधी वर्णापेक्षैकादेशस्य दध्यत्र इत्यादि संयोगान्त लोपापेक्षया यणः बहिरंगत्वेन असिद्धत्ववत् असिद्धत्वेन तत्प्रवृत्तिरिति भावः। षत्वग्रहणं तु न युक्तं ज्ञापकं त्रैपादिके अंतरंगे एतत् परिभाषायाः कार्यकाल पक्षेपि अप्रवृत्तेः विसर्जनीय सूत्र भाष्य सम्मतत्वात्। तात्पर्यं किमस्ति यत् समासोत्तरं ल्यप्रवृत्त्या यतो यदा अधि इति उपसर्गस्य इंगिति धातोः पूर्वं समासः भवति अक्त्वा तत्र अधि इ त्वा पूर्वं तो अधिपूर्वकात् इण धातोः त्वा प्रत्ययः तो इ त्व इति भवति। अनन्तरम् अधि इत्यस्य सम्बन्धे सति तत्र समासः भवति। समासस्य अनन्तरं ल्यप् कार्यं तेन अधीय इति जायते। तो ल्यप् प्रवृत्त्या पूर्वं पूर्वपद संबंधेन समासे जाते। पूर्व संबंधेन समासः भवति। समासे जाते संहितायाः नित्यत्वात् तत्र एकादेशः भवति। एकादेशे ल्यपि तुगपेक्षया पदद्वय संबंधी वर्णापेक्षैकादेशश्च अत्र एकादेशः यः वर्तते अत्र दीर्घरूपः एकादेशः पदद्वय संबंधी अपेक्षा सः बहिरंगः तुगपेक्षा तुग तत्र अन्तरंगः भवति इति कृत्वा तत्र एकादेशस्य असिद्धत्वात् अत्र तुकि सति अत्र अधीत्य रूपं निष्पद्यते। तो अत्र तु तादृशी स्थितिः वर्तते। तेन दध्यत्रीत्य संयोगान्त लोपापेक्षया यणा बहिरंगत्वेन असिद्धत्वात् असिद्धवत् असिद्धत्वेन तत्प्रवृत्तिरिति भावः अर्थात् तत्सदृश प्रवृत्ति भवति। किन्तु को सिचत इत्यत्र यः षत्वग्रहणस्य यत् फलं दत्तं वर्तते तद् युक्तं नास्ति। यतो हि षत्वादि विधानं यत् कार्यं वर्तते तत् त्रैपादिकं कार्यं। त्रैपादिक कार्य विषये बहिरंग परिभाषा न प्रवर्तते। वायुः इति सूत्रेण स परिभाषा ज्ञापिता भवति।
फलतः न तु अंतरंग परिभाषा न च कार्यकाल पक्षे न च यथोद्देश्य पक्षे कस्मिन्नपि पक्षे न प्रवर्तते उक्तम् अत्र त्रैपादिके अंतरंगे एतत् परिभाषायाः कार्यकाल पक्षेपि अप्रवृत्ते। अत्र प्रमाणं किमस्ति विसर्जनीय सूत्र भाष्य सम्मतत्वात् कर्मसारि और विसर्जनीयः इति सूत्रस्य यद्भाष्यं तद्भाष्य बलात् इति कल्पते। यत् सिद्धं बहिरंगम् अंतरंगे एषा परिभाषा तत्र त्रैपादिके कार्ये न प्रवर्तते इत्यर्थः। षत्वस्यापि पदद्वय संबंधी वर्णद्वय सापेक्षेतर अंतरंगत्वाभावात् षत्वस्यापि पदद्वय संबंधी षत्वमपि पदद्वय संबंधी वर्तते। तत्र पूर्वपदे तत्र निमित्तं वर्तते, उत्तरपदे तत्र तत्र उद्देश्यं वर्तते। अस्मादेतोः उभय पदोद्देश्यत्वस्य तत्र सत्वात् या निमित्तस्य सत्वात् अत्र षत्वमपि बहिरंगं वर्तते। षत्वस्य पदद्वय संबंधी वर्णद्वयापेक्षत्वेन अंतरंगत्वाभावात् तत्रापि अंतरंगत्वं नास्ति। न च अधीति इत्यावौ पूर्वं धातु सर्गेण युज्यते इत्याकादेशो अंतरंग इति वाच्यम्। तत्र पूर्वं धातु उपसर्गेण पश्चात् तत्र पूर्वं धातु उपसर्गेण विष्यते पश्चात् कार्येण एवं रीत्या अत्र अंतरंगः भवति एकादेशः अत्र उच्यते। तत्र कथ्यते साधनवाचक प्रत्योत्पत्त्यनन्तरमेव पदान्तर संबंध निमित्त कार्यात् पूर्वम् उपसर्ग संबंधेन तन्निमित्तकस्य अंतरंगम इति तदर्थो न तु प्रत्यय निमित्तादपि इत्यर्थः इति तात्पर्यम्। अर्थात् अत्र साधन बाधक प्रत्योत्पत्त्यनन्तरं साधन बाधकः यः प्रत्यय तस्य उत्पत्त्यनन्तरं पदान्तर संबंध निमित्त कार्यात् पदान्तर संबंध निमित्त कार्यं वर्तते अत्र तुक् कार्यम्। यतो हि यावत् तत्र समासः भवति तो समासने पूर्वोक्त्वा ल्यप् इति सूत्रेण ल्यप् प्रत्ययः भवति तो इत्यस्य स्थाने कदा स्यात् यदा अधि इत्यनेन तस्य समासस्य अधि पदद्वय संबंधित्वं तत्र वर्तते। पदान्तर संबंध निमित्त कार्यात् अत्र पूर्वम् उपसर्ग संबंधेन पूर्वं उपसर्गेण संबन्धः भवति तन्निमित्तं तत्र कार्यं वर्तते। अर्थात् तत्र लेप् कार्यं भवति अनन्तरं तत्र तुकः प्राप्तिर्भवति तो तन्निमित्तकस्य अंतरंगत्वम् इत्यर्थो न तु इति अर्थः तस्य वर्तते। न तु प्रत्ययनिमित्तत्वादपि प्रत्ययस्य निमित्तता तादृशी नास्ति। तदर्थे सति सम्प्रसारणाच्च इति सूत्रे भाष्ये स्पष्टं सम्प्रसारणाच्च सूत्रे तादृशं स्वरूपम् अत्र दत्तं वर्तते। तत्र च खट्वा ऊढ खट्वौढ इति विषये सवर्णदीर्घात् गुणः अंतरंगः सवर्णदीर्घात् गुणः अंतरंगः इत्युक्तं वर्तते। शुट्कात् पूर्व इति इत्यादि सूत्रेष्वपि इत्थम् उक्तं वर्तते। उपसर्गार्थेन पूर्वं संबंधः ततः प्रत्ययकृते उपसर्गेण संबंधः इति तत्र उक्तं वर्तते। शुट्कात् पूर्व इति सूत्रे उपसर्गार्थेन पूर्वं संबंधः क्रियते। तत्र उपसर्गार्थं पूर्वं धातु उपसर्गेण युज्यते पश्चात् कार्येण तो उपसर्गार्थेन पूर्वं संबंधः भवति ततः प्रत्ययेन तत्र संबंधः भवति। अर्थात् प्रत्ययकृते उपसर्गेण संबंधः इति संस्कृति इति स्थिते अंतरंग तरार्थक उपसर्ग निमित्तकः सुट् द्वित्वात् इतः पूर्वं भवति। संस्कृति इत्यत्र संकृति अथवा अन्यथा स्यात्। एवं च विशिष्टोपसर्ग निमित्तकत्वात् उपसर्गाश्रितम् उपसर्ग निमित्तं कार्यम् अंतरंगम्। एवं विशिष्ट उपसर्ग निमित्तकत्वात् विशिष्ट उपसर्ग कार्य निमित्तकत्वं यत्र वर्तते तर्हि उपसर्गार्थः श्रितं यत् कार्यम् उपसर्ग निमित्तं वर्तते तत्सर्वं कार्यमपि अंतरंग भवति। अस्मात् हेतोः तस्य अंतरंगता सिद्ध्यति। एवं रीत्या तत्र सम्यक् व्याख्यानं नागेशभट्टेनापि यत्र कृतं वर्तते। अत्र पुनः प्रश्नः भवति एवं तर्हि
परिभाषा कर्तव्या असिद्धं बहिरंग लक्षणम् अंतरंग लक्षण इति न वा कर्तव्या। किं करणीयम् एतस्मिन् विषये? भाष्यकारः कथयति एषा च न कर्तव्या, एषा च न कर्तव्या। इयं परिभाषा अत्र न करणीया, यतो हि आचार्यप्रवृत्तिर्ज्ञापयति भवति एषा परिभाषा इति। यदा वाह ऊठ इति ऊठं शास्त्रे। तात्पर्यं किमस्ति एतस्य? यदयम् अर्थात् दित्यवाह अस् इति स्थिते अत्र वाह सम्प्रसारणमेव कर्तव्यं, तत्कृते पूर्वाकादेश अत्र वहेर्णिः अत्र यत्र आदित्यं वहति या दितिं वहति दित्यं वहति इति रीत्या अत्र भैरुणि इति सूत्रे णि प्रत्ययः भवति। तेन णि इति सर्वापहार रूपे कृते सति दित्यवाट् इति रूपं भवति, दित्यौहा इति रूपं निष्पद्यते। एतस्मिन् विषये तत्र विचारः अस्ति। तत्र कीदृशः विचारः अत्र? यतो हि समयस्य साम्प्रतं तत्र न्यूनता वर्तते कृत्वा अत्रैव विरम्यते। श्वः एतस्मिन् विषये सम्यक् व्याख्यानं भविता। अधुना अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु भारतं, जयतु संस्कृतम्।